प्रिय दर्शकों नमस्कार, बहुत बहुत स्वागत है हमारे YouTube चैनल में। आज हम स्वस्थ वाचन, संपूर्ण स्वस्थ वाचन की वीडियो बनाई है। आप ध्यान से सुने और हमारे चैनल को सब्सक्राइब करें और वीडियो को ज़्यादा से ज़्यादा शेयर करें। धन्यवाद। हरि ओम आनो भद्रा क्रतवो यन्तु विश्ववतो दवदासो अपरीतास उद्भिदः देवानो यथा सदमिति व्रीदे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रा सुमतिर्यूयतां देवाना गुंगरातिरविनो निवर्तताम् देवाना गुंसखियमुपसेदिमा वायन् देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वयानि विदाहु महे वयम् भगं मित्रमदितिं दक्षमश्रीदम् अर्जमणं वरुणगुं सोममश्विना शरश्वतीनः सुभगामयस्करत तन्नो वातो मयो भुवातु वे खजन्तन्माता पृथिवी तत्पिता द्यौः तद्ग्रावाणः सोमसुतो मयो भुवस्तदश्विना शृणुतं जिह्णाजुवं तमीशानं जगतस्तस्तु कस्पतिन्दियन् जिन्वमवसेहुमहे वयम् पुखानो यथा वेदसाम सद्वृदे रक्षिता पायुरदवदः स्वस्थ ये स्वस्ति न इन्द्रो वृदश्रवाः स्वस्ति नः पुखा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु त्रिकादशवामरुतः वृष्णिमातरः सुवन्यावानो विदथे कुजगमायाः अग्निजिह्वामानवः सूरचक्षसो विश्वेनो देवा अवसागमन्निह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येम च विरजजतराः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनो विरवसेमहि देवहितं यदायुः सदमिन्नु शरदो अन्तिदेवा जतरा निश्चकरा जरसन्तनूनाम् उतराशो यतर पितरो भवन्ति मानो मदियारीरिखता युर्गन्तोः अदितिर्द्यौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयं नः पशुभ्यः गणानान्तवा गणपतिगुङ्गवामहे
प्रियाणान्त्वा प्रियपतिगुङ्हवामहे निधीनान्त्वा निधिपतिगुङ्हवामहे वशो मम आहमज निगर्भधम त्वमजासि गर्भधम्म अम्बे अम्बिकें बालिके नमः नयति कश्चन स सस्त्यस्वकः सुभद्रिकां काम्पीलवासिनीम् श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः शचीपुरन्दराभ्यां नमः मातृपितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः वास्तुदेवताभ्यो नमः स्थानदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः ॐ सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः द्वादशैतानि नामानि य पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अवीप्सितार्थसिद्ध्यर्थं पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां दिष्टो भगवान् मङ्गलायतनं हरिः तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगं स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तं जं नित्यं व्रजामि शरणं हरिं सर्वे स्वारम्भकार्येषु त्रयस्त्रिभुवनेश्वरा देवादिसन्तु न सिद्धिं ब्रह्मेशान जनार्दनाः विश्वेश्वं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गा भवानी मणिगणिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वतीं प्रणम्यादौ सर्वकार्यात् सिद्धये श्रीमन्महागणाधिपतये नमः।